राष्ट्रपति पदासीना द्रौपदी मुर्मू वर्या अद्य ओडिशा राज्यस्य बारीपदा क्षेत्रे अखिल भारतीय संथाली लेखक संघ सम्मेलनस्य सम्बद्धस्य साहित्यिक महोत्सवस्य च उद्घाटनसत्रे कुर्यात् प्रतिभागिताम्। कुलियाना इत्यत्र एकलव्यादर्श आवासीय विद्यालयस्य अपि कुर्यात् समुद्घाटनं राष्ट्रपतिः। राजस्थानस्य पाली, पीलीबंगा, बीकानेर इत्येतेषु क्षेत्रेषु अद्य कुर्यात् निर्वाचनप्रचारकार्यं प्रधानमन्त्री नरेन्द्र मोदी। राजसमन्द, उदयपुर इत्येतयोः क्षेत्रयोः भाजपा इत्येतद्दलाध्यक्षः जेपी नड्डा इत्यसौ सम्बोधयेत् जनसभे। अशोक गहलोत इत्येतं समेत्य मल्लिकार्जुन खड़गे अथ राहुल गांधी अपि निर्वाचनप्रचारे व्यस्तौ। तेलंगाना राज्ये एतस्य मासस्य 30 दिनाङ्के जायमानाय मतदानाय भाजपादलार्थम् अमितशाहः प्रचाराभियानार्थं पुनः सज्जः। बीआरएस, कांग्रेस इत्येते समेत्य ओवैसी इत्यस्य दलमपि स्वप्रचारसामर्थ्यं तत्र दर्शयति। भारत ऑस्ट्रेलिया देशयोः मध्ये रणनीतिकसहभागिताम् इतोपि दृढयितुं संवर्धयितुं च अद्य आरभ्यमाणमस्ति देशद्वयसम्बद्धं विशेषमन्त्रिस्तरीय वार्तोपवेशनम्। रक्षामन्त्री राजनाथ सिंहः, विदेशमन्त्री डॉ एस जयशंकरः च ऑस्ट्रेलिया देशस्य उपप्रधानमन्त्रिणा किं वा रक्षामन्त्रिणा अथ विदेशमन्त्रिणा च सह संवादं साधयिष्यतः। इस्राएल देशेन प्रस्तुता अल शिफा इत्याख्ये चिकित्सालये हमास इत्येतेन बद्धानां जनानां दृश्यांककसम्बद्धा दृश्यसामग्री अन्याः अपि गुप्तसूचनाः एतेन देशेन सन्ति सङ्गृहीताः इति तत्रत्य सैन्यदलीयं दृढकथनम्। भारतान्ताराष्ट्रीय चलचित्र महोत्सवस्य समारम्भः अद्य प्रभृति गोवा राज्ये। समारोहस्य उद्घाटनम् अद्य केन्द्रीय सूचना प्रसारण मन्त्री अनुराग सिंह ठाकुरः कुर्यात्। स्टुअर्ट गेट इत्यस्य कैचिंग डस्ट इत्येतेन चलचित्रेण भवेत् महोत्सवारम्भः। हॉलीवुड इत्यस्य अभिनेत्रे निर्मात्रे च माइकल डगलस इत्येतस्मै प्रदास्यते। तत्र सत्यजीत रे इत्याख्यः आजीवनोपलब्धिपुरस्कारः। सूर्योपासनायाः सूर्यषष्ठी इति चतुर्दिवसीयं महापर्व देशेन श्रद्धया उत्साहेन च आचरितप्रायम्। घट्टेषु भगवते भास्कराय अर्घ्यसमर्पणाय भक्तिभावधृताः दृष्टाः व्रतिजनाः। बिहारराज्यं समेत्य अखिले अपि देशे सूर्यषष्ठ्याः समीरः। अथ विश्वचषक प्रतियोगितायाः अन्तिमे निर्णायके च द्वन्द्वे ऑस्ट्रेलिया दलेन भारतीयं दलं पराजित्य वैश्विकचषकरूपा वैजयन्ती षष्ठवारं विजिता। प्रधानमन्त्री नरेन्द्र मोदी तावत् ऑस्ट्रेलिया क्रिकेट वृन्दम् उपाधिविजयार्थम् अथ भारतीयं दलं हृदयविजयार्थं वर्धापितवान्। अभिवादये, अहमस्मि नारायण दत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ विस्तृतीकृताः वार्ताः। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः अद्य प्रभृति नवम्बर मासस्य 22 दिनाङ्कं यावत् ओडिशान्ध्रप्रदेशयोः यात्रायां भविष्यति। यात्रायाः प्रथमे दिने अद्य राष्ट्रपतिः बारीपदा इत्यत्र अखिल भारतीय संथाली लेखक संघस्य 36तमस्य वार्षिकसम्मेलनस्य साहित्यिकमहोत्सवस्य च उद्घाटनसत्रे सहभागं कुर्यात्। अद्यैव कुलियानास्थले एकलव्य समादर्शावासीय विद्यालयमपि असौ उद्घाटयेत्। तत्रैव श्वः 21तमे दिनाङ्के राष्ट्रपतिः पहाड़पुर ग्रामे कौशल प्रशिक्षण केन्द्रस्य शुभारम्भं करिष्यति। एतदनन्तरं राष्ट्रपतिः बादाम पहाड़ इत्यस्य रेलस्थानकस्य निरीक्षणं करिष्यति अथ नूतनं रेलयानत्रयं हरितध्वज प्रदर्शनपुरस्सरं प्रचालयिष्यति। न्यू रायरङ्गपुर इत्यस्य प्रेषमण्डलस्य उद्घाटनम् अथ रायरङ्गपुर प्रेषमण्डलस्य स्मारकपुटकम् अपि लोकाय असौ अर्पयिष्यति। एतदतिरिच्य राष्ट्रपतिः बादाम पहाड़ रेलस्थानके पुनर्विकासकार्याय आधारशिलां स्थापयिष्यति। सहैव बादाम पहाड़ शालीमार एक्सप्रेस इति रेलयानेन बादाम पहाड़ स्थानकात् रायरङ्गपुरपर्यन्तम् असौ यात्रामपि करिष्यति। प्रधानमन्त्री नरेन्द्र मोदी सततं राजस्थानाय निर्वाचनप्रचारकार्यं कुरुते।
अद्य तदीया प्रथमा विजयसङ्कल्पसभा पाली इत्यस्य जार्डनस्थाने भवेत्। अनन्तरं सः पीलीबंगा इत्यत्र प्रचारयात्रां कुर्यात्। सायंकाले च बीकानेर इत्यत्र भविष्यति तदीया निर्वाचनप्रचारयात्रा अपरा। ह्यः प्रधानमन्त्री चुरू झुंझुनू इत्येतयोः स्थानयोः विशालजनसभाः सम्बोधितवान्। अथ राज्यप्रशासनं तत्रत्य विधिव्यवस्थां च समालोचितवान्। तत्रैव भाजपादलाध्यक्षः जेपी नड्डाः अपि अद्य राजसमन्द उदयपुर इत्येतयोः स्थानयोः जनसभे कुर्यात्। तत्रैव कांग्रेस दलम् अपि प्रचारकार्यरतम् अस्ति। अशोक गहलोत इत्येतं समेत्य मल्लिकार्जुन खड़गेः अथ राहुल गान्धिः अपि निर्वाचनप्रचारे व्यस्तौ स्तः। तेलंगानाराज्ये विधानसभा निर्वाचनं चरमस्तरे अस्ति। तावत् तत्र तेलंगानाराज्ये एतस्य मासस्य 30 दिनाङ्के जायमानाय मतदानाय भाजपादलार्थम् अमितशाहः प्रचाराभियानार्थं पुनः सज्जः दृश्यते। बीआरएस कांग्रेस इत्येते समेत्य ओवैसी इत्यस्य दलमपि स्वप्रचारसामर्थ्यं तत्र दर्शयति। उत्तराखण्डस्य उत्तरकाशी जनपदे निर्माणाधीनायां सेल्क्यारा सुरंगायां बद्धानां 40 संख्याकानां श्रमिकाणां ततः समुद्धाराय विशेषाभियानमिव प्रयत्नाः निरन्तरं विधीयमानाः सन्ति। सुरंगायाः अन्तः सर्वे श्रमिकाः सुरक्षिताः सन्ति। तेभ्यः नालिकाद्वारा पर्याप्तं भोजनं प्राणवायुसौविध्यं च प्रदीयमानमस्ति। अत्र 6 वैकल्पिकोपायेषु कार्यं प्रचलति। भारतप्रशासनस्य विभिन्नानि अभिकरणानि श्रमिकान् सुरक्षितरूपेण निष्कासयितुं युद्धस्तरे कार्यं कुर्वन्ति। प्रधानमन्त्रिकार्यालयः अपि तत्रत्यां स्थितिं निरीक्षमाणः अस्ति। राज्यप्रशासनेन सह निरन्तरं सम्पर्के अस्ति कार्यालयविशेषः एषः। एतन्मध्ये केन्द्रीयमन्त्री नितिन गडकरी इत्यसौ सेल्क्यारा सुरंगायां जायमानानां साहाय्योद्धारकार्याणां स्थलगतनिरीक्षणं सम्बद्धसमीक्षां च कर्तुं सेल्क्यारा क्षेत्रं प्राप्तवान्। सः अवदत् यत् श्रमिकाणां बहिरानयनाय अस्माभिः सर्वोच्चप्राथमिकतारूपेण कार्यं विधीयमानमस्ति इति। जो लोग हैं वहाँ लाइट है, काफ़ी खाली जगह है, लोग घूम रहे हैं, उनसे कम्युनिकेशन हुआ है और वहाँ उनको अभी हम लोग बाकी बातों के साथ इलेक्ट्रॉनिक्स और टेक्नोलॉजी का उपयोग करके हम लोग अलग अलग प्रकार की डिफेंस के सेक्रेटरी से बात हुई है कि ऑप्टिक फाइबर केबल डाल जा सकती क्या, पानी के लिए भी व्यवस्था हुई है, ऑक्सीजन की भी व्यवस्था हुई है और अभी उनका मॉरल ठीक है, वो भी हिम्मत से लड़ रहे हैं। एक प्रकार से एक आपदा के साथ लड़ाई है, सब हम लोग मिलकर उसके ऊपर जीतेंगे। भारत ऑस्ट्रेलिया देशयोः मध्ये रणनीतिक सहभागिताम् इतोपि दृढयितुं संवर्धयितुं च अद्य देशद्वयसम्बद्धं विशेषमन्त्रिस्तरीयवार्तोपवेशनम् आरभ्यमाणमस्ति। रक्षामन्त्री राजनाथसिंहः, विदेशमन्त्री डॉक्टर एस जयशंकरः च ऑस्ट्रेलियादेशस्य उपप्रधानमन्त्रिणा रक्षामन्त्रिणा च रिचर्ड माल्स इत्येतेन अथ तत्रत्येन विदेशमन्त्रिणा च सह संवादं साधयिष्यतः। एतस्मिन् वार्तापरे समुपवेशने वस्तुतः द्विपक्षगताः सर्वे अपि विषयाः चर्चिताः भवेयुः। इस्राएल सेनया गाजा क्षेत्रस्य सर्वतः बृहत् चिकित्सालयतः इतोपि गुप्तसूचनाः एकत्रिताः सन्ति। सेनायाः कथनमस्ति यत् अनेन सिद्ध्यति यत् हमास समूहद्वारा शिफा चिकित्सालये बन्दीकृतेषु एकमात्रं नोवा मार्सियानो एव बन्दिनः आसीत्। अधुना सेना बन्धकानां दृढप्रमाणानि प्रकाशयिष्यति। कथितमस्ति यत् अक्टोबर मासस्य 7 दिने हमास नरसंहारावधौ इस्राएलदेशतः बन्दीकृतेषु जनेषु कश्चन एकः नेपालदेशीयः, एकः च थाईलैण्डदेशीयः अस्ति इति। सेनायाः कथनमस्ति यत् हमास समूहः शिफा चिकित्सालये बन्धकान् गोपयन् आसीत् अथ तान् मारयन् अपि आसीत्। चिकित्सालयस्य अधः च भूगतान् आतङ्किमार्गान् निर्मितवान्। अथ स्पष्टमस्ति यत् हमास समूहः चिकित्सालयेभ्यः युद्धम् आरभते ततः च आतङ्कम् अपि प्रसारयति।
विश्वस्य सर्वतः बृहदायोजनेषु अन्यतमस्य इफ्फी इति भारतान्ताराष्ट्रियचलच्चित्रमहोत्सवस्य 54तमस्य संस्करणस्य समारम्भः अद्य प्रभृति गोवाराज्ये भवेत्। नवम्बर् मासस्य 20 दिनाङ्कात् 28 दिनाङ्कं यावत् आयोज्यमाने एतस्मिन् समारोहे विभिन्नेषु खण्डेषु 70,200 चलच्चित्राणि प्रदर्शयिष्यन्ते। समारोहस्य उद्घाटनम् अद्य केन्द्रीय सूचना प्रसारण मन्त्री अनुराग सिंह ठाकुरः डॉक्टर श्यामा प्रसाद मुखर्जी समन्तरवर्ति क्रीडाङ्गणे कुर्यात्। उद्घाटन समारोहे अभिनेता शाहिद कपूरः अभिनेत्री माधुरी दीक्षितः च स्वप्रस्तुतिं समक्षम् उपस्थापयेताम्। समारोहस्य प्रारम्भिकं चलच्चित्रं तावत् स्टुअर्ट् गैट् इत्यस्य निर्देशने निर्मितं कैचिंग डस्ट इत्येतत् स्यात्। ऐषमः सत्यजीत रे जीवनोपलब्धि पुरस्कारेण माइकल डगलस इत्येषः सम्मानितः जायेत। चलच्चित्रप्रदर्शनेन सह अत्र अनेकानि विशेषज्ञसत्राणि भविष्यन्ति, येषु सनी देओलः, रानी मुखर्जी, विजय सेतुपतिः, अन्ये च अनुभविनः कलाकाराः संवादं साधयेयुः। सूर्योपासनायाः सूर्यषष्ठी इति चतुर्दिवसीयं महापर्व देशेन श्रद्धया उत्साहेन च आचरितप्रायम्। क्रमे एतस्मिन् गतसायं श्रद्धालवः पवित्रघट्टेषु अस्तकालिकाय भगवते भास्कराय अर्घ्यं समर्पितवन्तः। सन्ध्याकाले अर्घ्यं समर्प्य बहवः श्रद्धालवः आरात्रिं घट्टेषु भक्तिगीतानि गायन्तः सूर्योदयस्य प्रतीक्षां कृतवन्तः। बिहारराज्यं समेत्य दिल्ल्याम्, असमराज्ये, पश्चिमबङ्गालराज्ये नद्याः पवित्रघट्टेषु आस्थान्वितः तत्रत्यः जनसम्मर्दः दिनद्वयमपि दृष्टिं गतः। अधुनैव च विशेषरूपेण पटनास्थितेषु घट्टेषु प्रातःकालिकाय उदीयमानसूर्याय अर्घ्यसमर्पणेन एतत् पर्व पूर्णतां गच्छति। अन्ताराष्ट्रिय क्रिकेट परिषदः एकदिवसीय विश्वचषक प्रतियोगितायाः अन्तिमे निर्णायके च द्वन्द्वे ह्यः रात्रौ ऑस्ट्रेलियादलेन भारतीयं दलं षट्स्तोभरक्षापुरस्सरं पराजितम्। अथ विश्वचषकरूपा वैजयन्ती षष्ठवारं विजिता। एतेन सहैव भारतीयदलस्य 12 वर्षाणाम् अनन्तरं पुनरपि स्वगृहे स्वकीयानां प्रशंसकानां दर्शकानां हि समक्षं विश्वविजेतृत्वरूपस्य सम्मानस्य प्राप्तेः स्वप्नः ध्वस्तः। तावत् ह्यः क्रीडिते अन्तिमे निर्णायके च द्वन्द्वे भारतीयदलेन पूर्वं क्रीडता 40-200 धावनाङ्कानाम् एव समर्जने साफल्यम् अवाप्तम्। तीव्रतारारम्भात् पश्चात् मध्यवर्तिनि क्रीडाक्रमे मन्दतावशात् अथ एकैकशः भारतीयक्रीडकानां क्रीडातः बहिर्भूतता कारणात् च भारतेन एतस्मिन् क्रमे अधिकधावनाङ्काः न अर्जिताः। तावत् विजयाय अपेक्षितानाम् 41-200 धावनाङ्कानां लक्ष्यं प्रति समर्पिताय विरोधिना ऑस्ट्रेलियादलेन आरम्भिकक्रीडकत्रयक्षतेः पश्चादपि स्पर्धापुरुषस्य ट्रेविस हेड इत्यस्य उत्कृष्टशताधिकधावनाङ्कानां समर्जनसाहाय्येन 43 एव कन्दुकक्षेपचक्रे लक्ष्यसन्धानं कृतम्। अथ एतेन सहैव कोटिभारतीयक्रीडाप्रेमिभिः प्रतीक्षिता विजयाशा धूलिसात् जाता। वस्तुतः एतेन पराजयेन सहैव विश्वचषकायोजकदलमपि वैजयन्तीमवाप्नोति इत्यस्य वारत्रयक्रमः अपि पिहितः जातः। भारतीयदलाय सन्तोषास्पदम् एतदेव यत् विराट् कोहली प्रतियोगितापुरुषपुरस्कारम् अवाप्नोत् इति। प्रधानमन्त्री नरेन्द्र मोदी तावत् ऑस्ट्रेलिया क्रिकेट वृन्दं विश्वचषक प्रतियोगितायाः विजयार्थं वर्धापितवान्। असौ सामाजिकान्तर्जालपटले एक्स इत्यत्र लिखितवान् यत् विश्वचषकरूपां वैजयन्तीं स्वायत्तीकर्तुम् ऑस्ट्रेलियादलाय वर्धापनम्। प्रतियोगितायाम् एतस्यां तदीयप्रदर्शनं सम्यगालक्षितम्। यदीयसमापनं तु भव्यजयरूपेण जातम्। ट्रेविस हेड इत्येतस्मै तदीयप्रदर्शनार्थं विशेषतः वर्धापनम्। प्रधानमन्त्री भारतीय क्रिकेट वृन्दस्य अपि उत्साहवर्धनं विहितवान्। तेन तत्र एक्स इत्याख्ये पटले एव सन्दिष्टं यत् प्रिय भारतीयदल भावत्की प्रतिभा संलग्नता च एतस्यां विश्वचषक प्रतियोगितायां विशेषतः आकर्षणताम् अभजताम्। भवद्भिः सभावं क्रीडितम् अथ देशस्य सम्माननं संवर्धितम्। वयं भवद्भिः सह अद्य अथ सर्वकालार्थं स्मः। एतत् वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।